आचरणं कुर्मः। ॐ विश्वानि देव सवितर्तुरितानि परासुवः यद्भद्रं तन्न आसुवः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिर्हरदिगन्तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो महर्षिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः नमः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चिन्तयामि। त्रिषष्टः पाठः प्रवृत्तः अथ त्रिषष्टितमः पाठः प्रवृत्तः। अत्र आदौ तावत् वयं सूत्रं पठितवन्तः अन्तः इति। अन्तः इति एकमेव सूत्रं पठितवन्तः। अत्र पदान्तस्य अनितेः नस्यणत्वं स्यात् उपसर्गस्थान्निमित्तात् परः चेत् इति अस्य अर्थः दृष्टः। हे प्राण इति रूपं णत्वयुक्तं साधितम्। ततः मित्राणि शास्ति इत्यर्थे मित्र इति उपपदे शास् धातोः क्विपि शास् इदं खलो इत्यनेन इत्वे दीर्घादिकं कृत्वा मित्रशीः इति प्रयोगः साधितः। तदनन्तरम् आशासः क्वौ उपधायाः इत्थं वाच्यम् इति आङ् उपसर्गपूर्वकात् शासधातोः क्विपि परतः इत्त्वविधानार्थम् इदं वार्तिकम् अस्माभिः पठितम्। ततः गिर् इति गृ निगरणे इति धातोः क्विपि गिर् इति शब्दः साधितः ऋत इद्धातोः इत्यनेन रपरत्वं कृत्वा इदादेशं कृत्वा रपरत्वं च कृत्वा एवमेव ऋपालनपूरणयोः इत्यनेन उदादेशं कृत्वा रपरस्सन् पूः पुरौ पुरः इत्यादीनि च रूपाणि साधितानि। गीः गिरौ गिरः पूः पुरौ पुरः इमानि रूपाणि साधितानि। एतावान् विषयः गते पाठे चर्चितः मन्ये भवताम् अत्र स्पष्टता स्यात्। एषः त्रिषष्टः पाठः अधुना तावत् चतुष्षष्टितमः पाठः अस्माकं क्रमे अस्य पूर्वकृदन्तप्रकरणस्य आरब्धः भवति। तत्र अग्रिमं सूत्रं भवति इस्मन्त्रन् क्विषु च एवं रीत्या इस्मन्त्रन् क्विषु च इति सूत्रे पदद्वयमस्ति। इस्मन्त्रन् क्विषु सप्तमी विभक्तेः बहुवचनान्तमस्ति। च इति अव्ययपदमस्ति। ततः प्रकृते ऊदुपधाया गोहः इत्यतः उपधायाः इत्यनुवर्तते खचि ह्रस्वः इत्यतः ह्रस्वः छादेर्घेद्युपसर्गस्य इति सूत्रात् छादेः इति च अनुवर्तते। षष्ठाध्यायस्य चतुर्थपादस्य एषः प्रसङ्गः अङ्गस्य इति अधिकारः यः अस्ति तस्मिन् अधिकारे इदं सूत्रम् अन्तर्भवति इति अस्ति। तर्हि सूत्रस्य अर्थं कुर्यामः ततः पूर्वमस्य विग्रहमपि पश्यामः। इस्मन्त्रन् क्विषु च इश्च मञ्च त्रञ्च क्विश्च इस्मन्त्रन् क्वयः तेषु इस्मन्त्रन् क्विषु एवमत्र इतरेतर योगद्वन्द्वः अवगन्तव्यः मन्यः। इस् अपि कश्चन प्रत्ययः भवति अथवा प्रत्ययस्य अन्ते श्रूयते मन् अपि प्रत्ययः भवति।
त्रन् इत्यपि प्रत्ययः भवति। तर्हि कः अर्थः? एषु नाम एते यदा परतः भवन्ति एते प्रत्ययाः, ये प्रत्ययाः इस्मन् त्रन् क्वि एते परिगणिताः अत्र सूत्रे। एक क्षणम्। आम्, एते ये परिगणिताः सन्ति सूत्रे ते। अ, तर्हि अत्र एतेषु प्रत्ययेषु परतः छादेः नाम तत्र णिजन्तः यः छद् इति धातुः अस्ति, छदि संवरणे सः णिचि परतः उपधा वृद्धिं प्राप्नोति अथवा भवति तस्य उपधा वृत्तिः अत उपधायाः इत्यनेन इत्यनेन अतः छादि इति धातुः तत्र सिद्धः भवति। हम्म? तर्हि छादिः यः णिजन्तः धातुः अस्ति तस्मात् परतः यदा इस्मन्त्रं क्वि एतेषु कोऽपि प्रत्ययः भवति तदा अस्य ह्रस्वः भवति। कस्य? छाद धातोः उपधावृद्ध्या यः आकारः लब्धः भवति दीर्घः तस्य स्थाने ह्रस्वादेशः भवति इति अस्य सूत्रस्य अर्थः भवति मान्यः। उदाहरणम् अस्ति तनुच्छत् इति। तत्र आ, तनुं छादयति इति अर्थे क्विप् च इत्यनेन क्विप् प्रत्ययः भवति णिजन्तात् धातोः। णिच् तु छद् धातोः हेतुमति च इत्यनेन भवति। छद् णिच् छद् इ अत उपधायाः छाद इ छादि। तर्हि तनु इति उपपदे सति छादि धातोः क्विप् कृतः क्विपः सर्वलोपः कृतः क्विपः एकदेशः क्वि इति भवत्येव यः च इस्मन्त्रन् क्वि क्वि क्विषु इत्यत्र पठितः एव अस्ति। तनधातोः तु तद् तनु इति धातु तस्य तन् इति अवशिष्यते। ततः आ, तनु छाद इति अस्ति खलु क्विपः सर्वलोपः ह्रस्वः कृतः तनु तनु छद् इति जायते खलु। ततः यः अत्र छकारः तस्य छकारस्य यः नकारोत्तरवर्ती उकारः तस्य उकारस्य ह्रस्वः भवति केन? क्षन्तव्यः, तुगागमः भवति केन? छे च इत्यनेन। ह्रस्वात् छे परे तस्य ह्रस्वस्य तुगागमः भवति। तनुत छ तनुत छद् श्चुत्वेन स्तोश्चुनाश्चु इत्यनेन तकारस्य चकारः भवति तनुच छद् तनुच्छत् इति तनुच्छद् इति भवति। ततः सुप्रत्ययः तस्य तु सर्व नाम हल्ङ्यादिनलोपः भवति। पुनश्च वावसाने इत्यनेन विकल्पेन चर्त्वं कृत्वा तनुच्छत् तनुच्छद् इति रूपद्वयमत्र भवति प्रथमाविभक्तेः एकवचने। ततः तनुच्छद् तनुच्छत् तनुच्छदौ तनुच्छदः तनुच्छदन् तनुच्छदौ तनुच्छदः तनुच्छदा तनुच्छदे तनुच्छदः तनुच्छदः तनुच्छदि इत्यादि निरूपणानि अन्यासु अपि विभक्तिषु अवगन्तव्यानि। एवम् अत्र एतत् सूत्रस्य विशेषः भवति। इदानीम् अग्रे ग्रन्थकारः किं कथयति तत् पश्यामः। महोदय आम्, नमस्कारः महोदय। नमो नमः। यदि क्विप् प्रत्ययः अस्ति तत्र पूर्वसूत्रे एव कर्तुं शक्नुमः किल? पूर्वस्मिन् सूत्रे एव किल? किं कर्तुं शक्नुमः इति मान्यः? क्विप् प्रत्ययस्य विधानस्य सूत्रम् अन्यत् अस्ति किल? क्विप् च। तत्र क्विप् च तस्मिन्नेव अन्तर्भवति। पुनः तत्र क्विप् किमर्थम् उक्तं तत्र पृथक्तया? कुत्र? न, क्विप् च इत्यनेन क्विप् भवति किल? परन्तु सत्यं चात् धातोः कृते भवेत् इति एव अस्ति वा? नास्ति खलु। एतेन सूत्रेण क्विप् प्रत्ययः न क्रियते। ओ, ह्रस्वः क्रियते। अस्तु अस्तु। क्विपि परतः अथवा अस्मिन् सूत्रे चकारादिधातोः उपधायाः ह्रस्वः भवति। अस्तु अस्तु।
हाँ। अस्तु महोदय, समीचीनं। क्विपि परतः छाद धातोः बुधायाः ह्रस्वः भवति। क्विप् विधानं क्विप् च इत्यनेन भवति। अस्तु, समीचीनम्, अवगतम् क्विप् अवगतम्। प्रत्ययः तु क्विप् च इत्यनेन भवति। अस्तु अस्तु, समीचीनम्। हम्म। इदानीम् अग्रे प्रतान् इति रूपं साधनीयम् अस्ति। प्रतान्, प्रशान्, तत्र विशेषः उच्यते। अनुनासिकस्य क्वि, समग्रं सूत्रम् अनुनासिकस्य क्विज्झलोः क्ङिति इति भवति। इति दीर्घः, नाम अनेन सूत्रेण दीर्घः भवति। मोनो धातोः इति किं वदति इति पश्यामः। ततः पूर्वं प्रतान् इत्यत्र कः धातुः इति चेत् प्र उपसर्गपूर्वकः तन धातु, तनु विस्तारे इति धातुः भवति। तर्हि तनुधातोः उकारस्य इति संज्ञा भवति, तन् अवशिष्यते, प्र तन्। क्विप् च इत्यनेन क्विप् भवति, तस्य सर्वलोपः भवति। तदनन्तरम् अत्र सूत्रं यत् स्मारितं वर्तते, अनुनासिकस्य क्विज्झलोः इति इत्यनेन सूत्रेण इति दीर्घः, नाम अनुनासिकान्तः यः धातुः अस्ति तस्य धातोः यः अकारः अस्ति तस्य स्थाने दीर्घः भवति। तर्हि तकारोत्तरवर्ती यः अकारः अस्ति तस्य अत्र दीर्घः एतेन क्रियते। दीर्घः यदा जातः तदा प्रतान्, प्रताम्, प्रतान् इति जातम्। तन् तन् इति धातुः अस्ति। प्रताम् इव जातं किल? न, धातुः तु नकारान्तः खलु, अतः प्रतान्। हम्म, अस्तु। एकक्षणम्। मोनो धातोः प्रायः प्रशान् एतस्य कृते उक्तम् अस्ति। पश्यन्तु अत्र व्याख्याता किमपि कथयति वा? हा, अनुदात्तो, हा, गमः अङ्कौ छोरिति तनुच्छत अनुनासिकस्य तनुं छादयति, तनेः शमेश्च क्विपि विशेषमाः। आमामाम्, तदेतत्। हा, अत्र तु नकारः स्वाभाव्यनेव अस्ति, धातुः एव अस्ति। अतः प्रतान् एतस्य विषये उक्तवान् किम्, अनुनासिकस्य गुज्जलोः इत्यनेन सूत्रेण दीर्घः भवति, प्रतान, सुप्रत्ययः हल्ङ्यादिन सोर्लोप, प्रतान् इति रूपं सिद्धं। प्रतान्, प्रतानौ, प्रतानः इत्यादीनि रूपाणि अत्र भवन्ति। द्वितीयं तु यत् सूत्रमुक्तं मोनो धातोः, तस्य सूत्रस्य प्रवृत्तिः अस्ति प्रशान् इत्यत्र, यतः तत्र प्र उपसर्गपूर्वकः शमु उपशमे इति धातुः अस्ति, तस्य शम् इति अवशिष्यते। अतः प्र शम् क्विप् च इत्यनेन क्विप् भवति, तस्य सर्वलोपः अनुनासिकस्य कुज्झलोक् इत्यनेन दीर्घः, शकारोत्तरवर्तिनः अकारस्य दीर्घः प्रशामु। तदनन्तरं मोनो धातोः इत्यनेन सूत्रेण मह नः धातुः, नाम धातोः यः मकारः अस्ति तस्य नकारादेशः भवति। अत्र मकारः अस्ति, अतः शम् इत्यत्र यः मकारः तस्य स्थाने नकारः भवति। प्रशान्, प्रशान्, प्रशा, हा, मोनो धातोः इति, हम्म, परस्य स्थाने नकारादेशः करोति। सत्यं। हम्म, पदान्ते। पदान्ते विद्यमानस्य करोति। अतः प्रशान् इति भवति, द्विवचने तु प्रशामु मकारः तथैव स्थास्यति, प्रशामौ, प्रशामः, एवम् अत्र रूपाणि ज्ञातव्यानि। अतः मोनो धातोः इत्यस्य सम्बन्धः प्रतान् इत्यत्र नास्ति। किमर्थं? यतः प्रतान् इति तु नकारान्तधातुः अस्ति। नकारान्तः स्वाभाव्येनैव सत्यम्। अस्ति धातुः इत्यस्ति। आम्, ततः
क्विप् प्रत्ययसम्बद्धान् इतोपि विशेषान् अत्र स्मारयति ग्रन्थकारः। किं कथयति अग्रे इति चेत् हा, छोः इत्यूट्, छोः शूडनुनासिके च इति किञ्चन सूत्रम्। तेन ऊठ् भवति तत्र प्रयोगः साधनीयः अक्षद्यूः इति। तत्र अक्षैः दीव्यति इति विग्रहे अक्ष इति तृतीयान्ते उपपदे दिवधातोः क्विच् चैतन्येन क्विप् प्रत्ययः भवति अक्षदिव्। क्विपः सर्वलोपः तदनन्तरं छोः शूडनुनासिके चैतन्येन सूत्रेण दिव इति धातोः यः वकारः अस्ति तस्य वकारस्य स्थाने ऊठ् इति आदेशः भवति। ऊठः ठकारस्य इति संज्ञा भवति उ इति अवशिष्यते। तर्हि अक्ष दि ऊ यणसन्धिः भवति दि उ इत्यनयोः अक्षद्यू विभक्तिकार्यं कुर्मः सुप्रत्ययः आगच्छति अक्षद्यूः इति ऊकारान्तः एषः शब्दः तस्य अक्षद्यूः इति रूपं सिद्धं भवति। तर्हि अक्षैः यः दीव्यति सः नाम क्रीडति सः अक्षद्यूः भवति इति अत्रापि क्विप् प्रत्ययस्य सम्बन्धः अस्ति अतः कारणात् एतदपि अत्र उक्तम्। सम्यक् मान्यः? आं महोदय। अग्रे ऊठः विधायकम् एकं सूत्रं पुनः अत्र स्मारयति ज्वरत्वर ज्वरत्वरसृग्विमवामुपधायाश्च इति सूत्रम् एतत् समग्रं भवति। एतेनापि ऊठागमः क्रियते ज्वरादीनां धातूनाम्। तर्हि अत्र अस्मिन् सूत्रे ज्वर त्वर श्रीव अव मव एते धातवः पठिताः सन्ति। आम्। तर्हि प्रकृते जूः जूरौ जूरः एवं रूपाणि साधनीयानि सन्ति। तर्हि ज्वररोगे इति धातुः भवति रेफान्तः ज्वर कुच् इत्यनेन कुप् प्रत्ययः भवति तस्य सर्वलोपः ज्वर इति अवशिष्यते। तर्हि आम् एतेन किं क्रियते ज्वर इति धातौ यः वकारः अकारश्च अस्ति खलु तयोः द्वयोः स्थाने ऊठ् इति आदेशः क्रियते। ज्वर एवमस्ति खलु पश्यन्तु अत्र ज्व ज्व र एषः यः व अस्ति तस्य स्थाने ऊ क्रियते किं जायते जूर् शब्दः कः सिद्धः भवति जूर् केवलं व इति व्यञ्जनस्य स्थाने न वकाराकारयोः द्वयोः अपि स्थाने जू इति तर्हि जूर् इति सिद्धं भवति सम्यक् ततः अर् रोगः ओ जूः इत्युक्ते रोगः एव अस्ति वा? हम्म। अस्तु अस्तु। जुरौ जूरौ द्वौ रोगौ जूरः बहवः रोगाः इत्येव चिन्तयामि यतः ज्वर रोगे इति अस्ति धातुः क्विप् प्रत्ययः अत्र कृतः अस्ति कल्पद्रुमे किं कथयति पश्यामः आकाशः इति अर्थः अस्ति सरस्वती पिशाची जवनं त्वरागमनं गमनम् एवं बहवः अर्थाः सन्ति धातोः अर्थं स्वीकुर्मः चेत् तर्हि तु रोगः एव भवेत् न? अथवा रोगस्य कर्ता यदि कर्तृकृत् कर्तृर्थे यदि प्रत्ययः स्वीकरणीयः तर्हि रोगस्य कर्तापि जूः भवितुम् अर्हति अतः धातूनाम् अनेकार्थाः भवन्ति अत एव तत्र कल्पद्रुमे आकाशः सरस्वती गमनम् इत्यादयः अन्येपि अर्थाः दृश्यन्ते वाङ्मये द्रष्टव्यः एषः प्रयोगः कुत्र कृतः स्यात् इति सम्यक् मान्यः आं महोदय। एवमेव तूः एतदपि अस्ति
त्वरधातुः अस्ति अत्र त्वरा सम्भ्रमे त्वरा नाम शैघ्र्यार्थे भवति क्विप् चेत्यनेन क्विप् प्रत्ययः क्रियते त्वर क्विप् अत्रापि त्वर इत्यत्र यः व अस्ति तस्य स्थाने ऊठ् क्रियते ऊठ ऊ अवशिष्यते तर्हि त उ र तूर् इति शब्दः जायते सुप्रत्ययस्य हल्ङ्यादिना लोपः रेफस्य विसर्गः तूः तूरौ तूरः यः त्वरते सः तूः इति अवगन्तव्यम् इत्युक्ते यः शीघ्रं गच्छति इति वा त्वरा भवितुमर्हति तथा एवं वा अस्तु ज्वरत्वर तस्य सूत्रस्य सर्वाणि उदाहरणानि वदन् अस्ति प्रायः ज्वरत्वर स्त्रीभ्य विमामुदाहयाश्च अग्रिमः धातुः अस्ति अत्र स्रिवि अर्थात् स्रिव स्रिवु गतिशोषणयोः तस्य स्रिव् इति अवशिष्यते क्विप् प्रत्ययः तस्य सर्वलोपः तर्हि एतेन ज्वरत्वरस्त्रिभि विमामुदाहयाश्च इत्यनेन किं क्रियते स्रिव इति धातुः यः वकारः अस्ति यश्च इकारः अस्ति इकारवकारयोः स्थाने ऊठ् क्रियते तस्य ऊ अवशिष्यते तर्हि का स्थितिः जाता स र ऊ व स्रूव इति जाता न स्रिव इति धातुः अस्ति खलु न स्रिव स्रिव एकक्षणम् हा क्षन्तव्यम् अन्त्यः यः वकारः अस्ति खलु अपि च ततः पूर्वम् उपधाभूतः यः इकारः तयोः द्वयोः स्थाने ऊठ् इति क्रियते तर्हि तु स र उ स्रू इत्येव लब्धम् उकारान्तः शब्दः लब्धः अतः तः नाम स्रू इति शब्दात् अधुना सुप्रत्ययः सस्य ऋतुविसर्गे सति स्रूः इति रूपं सिद्धमस्ति स्रूः स्रूरौ स्रूरः स्रूः स्रूवौ स्रूः एकक्षणम् स्रिव एकक्षणम् हा त्रिप् इत्युक्ते स्रूः स्रुवौ स्रुवः एवं भवेत् रूपाणि स्रूः स्रुवौ स्रुवः स्रिव नाम गतिशोषणयोः स्रूः नाम यः गतिं करोति अथवा यः शोषणं करोति सः स्रूः एवम् अवगन्तव्यम् एवं खलु अस्तु मान्यः अस्तु अस्तु महोदय अग्रे कथ्यते ऊढ् वृद्धिः जनान् अवतीति जनौः जनानाम् अवनम् अवति अर्थात् रक्षति यः सः जनौः भवति कथं जन इति उपपदे अवरक्षणे इति धातोः क्विप् प्रत्ययः भवति तस्य सर्वलोपः ज्वरत्वरस्त्रिभ्य विमामुदायाश्च इत्यनेन सूत्रेण ऊठ् भवति नाम अवधातौ यः अकारः अस्ति वकारः च अस्ति द्वयोः स्थाने अपि ऊठ् भवति ऊठः ऊ अवशिष्यते का स्थितिः जाता जन ऊ सम्यक् एषः ऊठ् अस्ति अतः एते धत्यूठ्सु इत्यनेन सूत्रेण वृद्धिः जायते जन गुणः प्राप्तः गुणं प्रबाध्य वृद्धिः जायते जनौ इति जायते ततः महोदय विभक्तिकारिणां परन्तु हा जन इति सूत्रे नास्ति किल ज्वरत्वरस्रिभ्यः जन तु उपपदम् अस्ति ओ सूत्रे पठितः यः अवधातु सः तु अस्ति खलु आ अस्तु जन ओके ज्वर जनावति इति श्रेव वा अस्तु अवमव उपपदसमासः अस्ति उपपदसमासः अस्ति वा एवम् उपपदसमासः अस्तु अतः जना जनानां रक्षणं यः करोति सः जनौः परन्तु विभक्ति श्रूयते न जनानवति तत्र समासः नास्ति किल जनानवति इति सः विग्रहः विग्रहः अस्ति अस्तु कृत कृतवृत्तेः हम्म, लौकिकविग्रहः सः एवमेव अस्तु पञ्चवृत्तीनामपि विग्रहाः भवन्ति खलु हम्म, कृत्तद्धितसमासैकशेषसनाद्यन्तधातुरूपाः पञ्चवृत्तयः व्याकरणस्य भवन्ति आसामवृत्तीनां विग्रहः भवति अतः अत्रापि जनान् अवति इति विग्रहवाक्यम् अस्ति ततः अलौकिकविग्रहवाक्यं तदनन्तरं जन इति उपपदे सति
अवधातोः क्विपि ऊठी वृद्धौ विभक्तिकार्ये कृते च जनौः इति रूपम्। ग्लौ इति औकारान्तः यः शब्दः पठ्यते तद्वत् अत्रापि रूपाणि भवन्ति इति अवगन्तव्यम्। अस्तु महोदय। जनावौ जनावः एतद् द्विवचनं बहुवचनं च। ज्वरत्वर इत्यत्र अग्रिमः धातुः भवति आ, मव। मव। हा, मव इति धातुः भवति। तस्मात् धातोः मव बन्धने बन्धनार्थकः धातुः क्विप् च इत्यनेन क्विप् प्रत्ययः भवति। ज्वरत्व त्वर श्रीविमामुदायाश्च इत्यनेन सूत्रेण मकारोत्तरवर्ती अकारः वकारश्च यः अस्ति तयोः द्वयोः अपि स्थाने तत्र ऊठ् इति आदेशः क्रियते तस्य उ अवशिष्यते तर्हि म उ मू सुप्रत्ययः विभक्तिकार्ये कृते मूः मुवौ मुवः एवम् उदाहरणानि अत्र भवन्ति। सूपसर्गः योजितश्चेत् सुमूः सुमौ सुंवः एवम् ऊकारान्त पदरूपाणि भवन्ति। एवं खलु मान्यः? आम् आम् महोदय, पश्यन्तु अस्मि। ततः मूः मुरौ मुरः। मूः इति उदाहरणविषये कथयति राल्लोपः इति कथयति। तर्हि अत्र यः धातुः भवति सः भवति मूर्च्छा कौटिल्यगतौ। मूर्च्छा आदित् अस्ति तस्य आकारस्य लोपः भवति। न न, मूर्च्छा कौटिल्यगतौ नास्ति, मूर्च्छा मोहनसमुच्छ्राययोः इति द्वयोः अर्थयोः भवति। आकारः तस्य इत्संज्ञान् लभ्यते, मूर्च्छ् इति अवशिष्यते। मूर्च्छा कुच्च इत्यनेन कुत् प्रत्ययः क्रियते। ततः हम्म, प्रकृते स्मारयन् अस्ति मूले पश्यन्तु राल्लोपः। राल्लोपः इत्यनेन सूत्रेण नाम रेफात् परतः विद्यमानः यः छकारः तस्य लोपः क्रियते। रात् लोपः अनुवृत्त्या छकारः लभ्यते, तस्य लोपः क्रियते। किम् अवशिष्यते तर्हि? मुर् इत्येव अवशिष्यते। मुर् इत्यतः तर्हि सुप्रत्यये क्वित्तु पूर्वं भवति तस्य सर्वलोपः भवति। सुप्रत्यये रोरुपधाया दीर्घैकः इत्यनेन उपधाया दीर्घः भवति मूर् इति जायते। सोर्लोपे विभक्तिकार्ये कृते मूः इति प्रथमविभक्तेः एकवचने, द्विवचने मुरु मुरः च बहुवचने इमानि रूपाणि अवगन्तव्यानि। सम्यक् मान्यः? आम् महोदय। अग्रिमः धातुः अस्ति पश्यन्तु स्मारेण अस्ति ध्रुवी। अर्थात् मूर्च्छाधातोः रूपाणि तु दृष्टानि मुहुः मुरु मुरः। इदानीं ध्रुवी धातुः अस्ति एकः, ध्रुवी ईदित् अस्ति एषः धातुः, ध्रुव इति अवशिष्यते। अस्य धूः इति रूपं सिद्धं भवति। तर्हि अत्र ध्रुवी इति यः धातुः तस्मात् क्विब् भवति तस्य सर्वलोपः भवति। राल्लोपः इत्यनेन प्रकृते अपि रेफात् परतः विद्यमानस्य वकारस्य लोपः भवति। धुर् इति अवशिष्यते। पुनः पूर्वदेव प्रत्यय हल्ङ्यादिन तस्य लोपः गोरुपदः दीर्घैकः इत्यनेन रेफस्य न उबधाया दीर्घः रेफस्य च विसर्गः धूः। द्विवचने धुरौ बहुवचने धुरः धुरं धुरौ धुरः धुरा इत्यादीनि रूपाणि तत्र भवन्ति मान्याः। सम्यक् स्पष्टम्? विचित्राणि रूपाणि सन्ति हा हा, महोदय। व्यवहारे तथा न सन्ति तथापि अस्ति। आम् आम्। तर्हि अद्य एतावत् पर्याप्तम्। आम् अथवा महोदय, अस्तु, समीचीनं समीचीनम् तर्हि अस्ति। मङ्गलाचरणं कुर्मः। अन्यः कोऽपि प्रश्नश्चेत् प्रष्टुमर्हन्ति। अस्तु मान्यः। ॐ विश्वानि सवितर्तुरितानि परासु वा यद्भद्रं तन्न आसु वा। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिः विभृजयतेतराम्। पूर्वार्धे कथिता सूर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायन पतञ्जलिभ्यः शुद्धविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृतन्तप्रकरणस्यास्य
अस्माकं क्रमे चतुष्षष्टितमः एषः पाठः सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयम् आदाय पुनः उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः, भवद्भ्यः श्रोतृभ्यः मान्याः। शुभदिनं भवतु। नमो नमः।